Parvanya Rogo Gata Sava
निश्चितं रोहितं श्रीशस्त्रेयं साधिमां त्वां प्रपन्नं कविं पुराणमनुशासितार मनोरमीयां समनुस्मरेत्य सर्वस्य भागारमचिन्त्यरूप मादेत्य भरणं तमसत्परस्ता पश्यामि देवास्तव देवदेहे सर्वांस्तथा भूतविषेणसङ्गा ब्रह्माणमीशं कमलासनस्थ विशिष्य सर्वा मुर्गास्य अनेकबाहुधरवक्त्रनेत्र पश्यामि त्वां सर्वतोऽनन्तरूपं मां न पुनस्तवारे पश्यामि देशेश्वरवीश्वरूपा केचिनं गरिणं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां निरीक्षं समन्तात् द्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यमनन्तबाहु शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुत स्ववक्त्रं स्वदेशभावेष्वमिदं अनन्तं यावापृथेयो इदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमोऽग्रन्तवेदं लोकत्रयं त्वद्यधिकं महात्मम् हमीहि त्वां सुरसङ्ग्राहितन्ति प्राञ्जलयोगिनन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कराणि भूद्वादित्या वसवो ये साध्या विश्वेष्टिनो मरुत सोष्मभाष्ट गन्धर्वयक्षा सुरसिद्धसङ्घा वीक्षन्ति
सर्वप्रविश्यत्यनुरज्यते रक्षांसि विधिहो द्रवन्ति सर्वे नमस्यान्ति तसेतसङ्गा तस्मात् तेन गवीरसे ब्रह्मणोऽप्यादिपते अनन्तवीरे सजलनिवास त्वमक्षरं समाविरेव पुरुषपुराण त्वमस्य विश्वस्य परं विधानं धिक्काश्रीवेद्यं च परं च धाम त्वया वायुर्यमो मे वरुणशशाङ्क प्रजापतिस्त्वं सपितामहस्य नमस्ते सुसहस्रकृत पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादसकृष्टदस्ते नमोऽस्तु ते सर्वदेव सर्व अनन्तवीर्या निर्विघ्नस्त्वं सर्वं समाप्तो हिततोऽसि सगेति मत्वा सर्वं हे कृष्ण हे राघव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन भावि यच्चावहासार्थमशक्तिदोषि विहारशय्या सर्वभोजनेषु एकोऽथवाप्यच्युतसहस्रमक्षं तच्छामहे त्वामहमक्षमेव हिताशिलोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीया नमस्ते कुतोऽन्यो लोकत्रयेभ्यः तस्मात् प्रणम्य प्रणिधाय कायं प्रसादयित्वा महमीशमीजं हितेव पुत्रस्सखेव सख्यो प्रियप्रियायार्हसि देवसोऽहम् त्वमेव माता च पिता त्वमेव बन्धु सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव देव। राम। श्री गीता जी का पाठ 10वां अध्याय
श्लोक संख्या 21 से 30 तक। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवो इन्द्रियाणां मनस्तस्मि भूतानामस्मि चेतना रुद्राणां शङ्करस्तस्मि वेत्तेषु यक्षरक्षसां वसूनां पावकस्तस्मि मेरुः शिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं विरामास्म्येकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चेत्वरथः सिद्धानां कपिलो मुनिः उच्चैस्तवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपाम् आयुधानामहं वज्रं धेनूनामस्मि कामधो प्रजनसास्विकं दर्प सर्पाणामस्मि वासुकी अनन्तस्तास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमासस्मि यमः संयमतामहम् प्रह्लादस्तास्मि दैत्यानां कालदतामहम् मृगाणां च मृगीन्द्रोऽहं वैनतेयस्य पक्षिणाम् प्रह्लादस्तास्मि दैत्यानां कालदतामहम् मृगाणां च मृगीन्द्रोऽहं वैनतेयस्य पक्षिणाम् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् कृष्णं वन्दे जगद्गुरुम्। हरे शरणं हरे शरणं हरे शरणं हरे शरणं हरे शरणं